विशुद्धये तत्रैकाग्रम् तत्रैकाग्रम् मनः कृत्वा मनः कृत्वा यत यतचित्तेन्द्रियक्रियः यतचित्तेन्द्रियक्रियः उपविश्यासने उपविश्यासने युञ्ज्यात् युञ्ज्यात् योगमात्म योगमात्म विशुद्धये विशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रिय उपविश्यासने युञ्ज्यात् मात्म विशुद्धये तत्रैकाग्रम् मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् యోగ యోగమాత్మ విశుద్ధే తాగ్రం మన తైకాగ్రం మన తైకాగ్రం మనఃకత్ यतचित्तेन्द्रियक्रियाः यतचित्तेन्द्रियक्रियाः तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक् तत्रैकाग्रम् मनः कृत्वा यतचित्तेन्द्रियक्रियाः तत्रैकाग्रम् मनः कृत्वा यतचित्तेन्द्रियक्रियाः श यासने युञ्ज्यात्सने युञ्ज्यात् उपविश युञ्ज्यात् योगमात्मविशुद्धये गमात्मविशुद्धये धये यो गमात्मविशुद्धये उपविश यासने युञ्ज्यात् योगमात्मविशुद्धये उपविश्यासने यासने युञ्ज्यात् योगमात्मविशुद्धये उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रम् मनः कृत्वा यतचित्तेन्द्रिय क्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रम् मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रम् मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने विशुद्धये तत्र आसने ऑन दट सीट उपविश्यंगी सीटेड हिज माइंड सेंस ऑर्गन्स एंड ऑल अंडर कंट्रोल माइंड एकाग्रम कृत्वा ही शुड फोकस इट Atma vishuddhaye, for the purification of his inner self, yogam yunjyat, he should perform yoga practice. He should sit still, restraining the activities of all organs of action and perception. He should still his mind and with concentration perform his spiritual practice. Tatra asane, a asana -mupai, upavishya kurchoni,

చిత్తవృత్తులను నిరోధించి యోగాభ్యాసం చె తగ్రం మనఃక త్రైకాగ్రం కృత్వా, తాగ్రం మనఃక త్రైకాగ్రం మనఃక త్రైకాగ్రం మనఃక త్రైకాగ్రం

यतचित्तेन्द्रियक्रियः यतचित्तेन्द्रियक्रियः तत्रैकाग्रं मनः कृत्वा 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 यतचित्तेन्द्रियक्रियः मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् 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 यो गमात्मविशुद्धये योगमात्मविशुद्धये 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 उपविश्यासने युञ्ज्यात् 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 योगमात्मविशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः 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 उपविश्यासने युञ्ज्यात् योगत्म विशुद्ध